98तमं दशकं, दशकं 98, निष्कलब्रह्मोपासनम्। यस्मिन्नेतद्विभातं यत इदमभवत् येन चेदं य एतत् यस्मादुत्तीर्णरूपः खलु सकलमिदं भासितं यस्य भासा। यो वाचां दूरदूरे पुनरपि मनसां यस्य देवा मुनीन्द्राः नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते। श्रीगुरुवायूरप्पा शरणम्। जन्माथो कर्म नाम स्फुटमिह गुणदोषाधिकं वानयस्मिन् लोकानामूतये यः स्वयमनुभजते तानि मायानुसारी। बिभ्रच्छक्तिररूपोऽपि च बहुतररूपोऽवभात्यद्भुतात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते। श्रीगुरुवायूरप्पा शरणम्। नो तिर्यञ्चन्न मर्त्यं न च सुरमसुरं न स्त्रियं नो पुमांसं न द्रव्यं कर्म जातिं गुणमपि सदसत्त्वापि ते रूपमाहुः। शिष्टं यत्स्यान्निषेधे सति निगमशतैः लक्षणावृत्तितस्तत् कृच्छ्रेणावेद्यमानं परमसुखमयं भाति तस्मै नमस्ते। श्रीगुरुवायूरप्पा शरणम्। मायायां बिम्बितस्त्वं सृजसि महदहङ्कारतन्मात्रभेदैः भूतग्रामेन्द्रियाद्यैरपि सकलजगत् स्वप्नसङ्कल्पकल्पम् भूयः संहृत्य सर्वं कमठ इव पदान्यात्मना कालशक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते। श्रीगुरुवायूरप्पा शरणम्। शब्दब्रह्मेति कर्मेति अणुरिति भगवन् काल इत्यालपन्ति त्वामेकं विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानम्। वेदान्तैर्यत्तु गीतं पुरुषपरचिदात्माभिधं तत्तु तत्त्वं प्रेक्षामात्रेण मूल प्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते। श्रीगुरुवायूरप्पा शरणम्। सत्त्वेनासत्तया वा न च खलु सदसत्त्वेन निर्वाच्यरूपा धत्ते या सावविद्या गुणफणिमतिवत् विश्वदृश्यावभासम्। विद्यात्वं सैव याता श्रुतिवचनलवैः यत्कृपा स्यन्दलाभे संसारारण्यसद्यस्त्रिटनपरशुताम् एति तस्मै नमस्ते। श्रीगुरुवायूरप्पा शरणम्। भूषासु स्वर्णवद्वा जगति घटशरावादिके मृत्तिकावत् तत्त्वे सञ्चिन्त्यमाने स्फुरति तदधुनाप्यद्वितीयं वपुस्ते। स्वप्नद्रष्टुः प्रबोधे तिमिरलयविधौ जीर्णरज्जोस्तयद्वत् विद्यालाभे तथैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते। श्रीगुरुवायूरप्पा शरणम्। यद्भीत्योदेति सूर्यः दहति च दहनो वाति वायुस्तथान्ये यद्भीताः पद्मजाद्याः पुनरुचितबलीनार्हन्तेऽनुकालम्। येनैवारोपिताः प्राक् निजपदमपि ते च्यावितारश्च पश्चात् तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्ण कुर्मः प्रणामम्। श्रीगुरुवायूरप्पा शरणम्। त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्र्यक्षरस्यैकवाच्यं त्रीशानामैक्यरूपं त्रिभिरपि निगमैः गीयमानस्वरूपम् तिस्रोऽवस्थाविदन्तं त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वं त्रैकाल्ये भेदहीनं त्रिभिरहमनिशं योगभेदैर्भजे त्वाम्। श्रीगुरुवायूरप्पा शरणम्। सत्यं शुद्धं विबुद्धं जयति तव वपुः नित्यमुक्तं निरीहं निर्द्वन्द्वं निर्विकारं निखिलगुणगणव्यञ्जनाधारभूतम् निर्मूलं निर्मलं तत् निरवधिमहिमोल्लासि निर्लीनमन्तः निस्सङ्घानां मुनीनां निरुपमपरमानन्दसान्द्रप्रकाशम्। श्रीगुरुवायूरप्पा शरणम्। दुर्वारं द्वादशारं त्रिशतपरिमैलषष्टिपर्वाभिवीतम् सम्भ्राम्यत्क्रूरवेगम् क्षणमनुजगदाच्छिद्य सन्धावमानम् चक्रन्ते कालरूपं व्यथयतु न तु मां त्वत्पदैकावलम्बम् विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौघात्। विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौघात्। विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौघात्। सदा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। श्रीगुरुवायूरप्पा शरणं। श्रीहरये नमः।